वर्षामस्याः नववर्षानादनार्थे प्रथमतः अद्यपाद्यादि वर्षासंस्थाप्य ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद भूमिं विश्वतो अत्यधिष्ठदशान्तरम् पुरुष एवेदं सर्वम् यद्भूतं यश्च भव्यम् उदामृतत्वशेषाः धर्मेणाधिरोपरि एतावानस्य महिमा अलोचायागस्य पूरुषः आलोश्च विश्वाभूतानि विमादस्यामृतद्भिः कृपालोद्भुवे पुरुषः आलोस्येहा भवात् पुनः ततो विश्वं जग्रामतो साराजने अभि अस्मात् विराजजायत विराजो अधिपूरुषः सजातो पक्षरिक्षतः पश्चात् भूमतो पुनः यत्पुरुषेण हविषा देवायज्ञमतन्वतः वसन्तो अस्यास्तेनाद्यम् ग्रीष्मयुग्मशरद्धविः सप्तास्याकन्वरिकयः त्रिसप्तस्तविधकृताः देवायज्ञत्यन्तन्वाः अवत्नं पुरुषः भजमो तं यज्ञं वरदिः प्रोक्षन्नः पुरुषं जानवग्रतः तेन देवायजन्ता आद्यारुषयश्च गोविन्दा गोविन्दा सर्वभूतः संभृतं हृदाख्यम् अशोकश्रावचक्रेमादित्यानो आरण्यां ग्राम्याच्चहे तस्मादस्माजायन्तः ये चोभयादतः रावोहयज्ञरे तस्मादो तस्माच्छादापयापयः यत्पुरुषं विदधुः प्रतिभाव्यकल्पयन् मुखमुखिमस्य मौभावो बाहुरोगारुच्यते ब्राह्मणोऽस्य मुखमासेतु बाहुराजन्यकृतः गोविन्दा ब्राह्मणोऽस्य मुखमासेतु बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः अध्यात्मं शूद्र अजायतः चन्द्रमा मनसो दानः चक्षुषोर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत आभ्यामासीदान्तरिक्षं शीर्ष्णोऽध्यौ समवर्त्यत अभ्यां भूमध्यजस्तोनादो तथा लोकाहं न कल्पयन् यज्ञेन यज्ञमयनन्त देवाः तानि धर्माणि कृतमान्याः सन् देहागं महिमा गच्छन्ते यत्र पूर्वे साध्या सन्ति देवा गोविन्दा ॐ गच्छन्यो रावणीमहे कालं यज्ञाय कालं यज्ञपदे देवी सत्यरस्मनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातुर्भेजनो चन्ना अस्तु द्विपदे संचतुष्पदे ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै।